संधि वर्णविधि वर्तते पंच संधयाः वर्तन्ते असंधि हलसंधि विसर्ग संधि प्रतिभाव संधि स्वादि संधि अत्र अच संधे अनेके प्रकाराः वर्तन्ते तत्र अस्ति दीर्घ संधि गुण संधि वृद्धि संधि असंधि अयादि संधि पूर्वोक्त संधि परलोक संधि इति अत्र दीर्घ संधे उदाहरणमस्ति आ अकारात् परे अकारः भवति चेत् अकारः भवति अकारात् परे अकारः अस्ति चेत् इकारः भवति अकारात् परे उकारः अस्ति चेत् उकारात् परे उकारः भवति चेत् उकारः भवति इकारात् परे इकारः भवति चेत् इकारः भवति उदाहरणानि सन्ति एतस्य विद्यालयः श्रीशः उत्तरिकारः विश्वदयः इति एतानि एतस्य उदाहरणानि सन्ति गुणसन्धेः अपि तथैव अस्ति गुणत्रयमस्ति अत्र दीर्घ संधे सूत्रमस्ति अकाक्षवर्णे गुण संधे गुण संज्ञा वर्तते अनेगुणा इत्यनेन सूत्रेण आ ए ओ इति त्रयाणां वर्णानां अत्र अकारस्य स्थाने गुणद्वयं भवति अकार अल च एकारस्य अकारस्य इकारस्य च स्थाने एकारगुणः भवति अकारस्य उकारस्य च स्थाने ओकारगुणः भवति अत्र उदाहरणमस्ति कृष्णर्थिः तबलकारः एतस्य उदाहरणमस्ति अत्र उदाहरणमस्ति उमेशः उमाधरे ईशः एतस्य उदाहरणमस्ति गङ्गाधरमुदकं गङ्गोदकम् इति एवञ्च तृतीयः सन्धि वर्तते वृद्धिसन्धि वृद्धिसन्धे यदा वयं चर्चां कुर्मः तत्र वृद्धिसंज्ञकाः वर्णाः सन्ति आकारः ऐकारः ओकारश्च अत्रापि तथैव प्रक्रिया वर्तते अकारस्य स्थाने आर् आर् च वृद्धि भवति तत्र सूत्रम् एकं नियामकम् अस्ति उपसर्गात् ऋति धातौ इति सूत्रं तत्र रूपं भवति प्रार्थयति प्रार्थयति भवति तदा रूपं भवति प्रार्थयति इति अन्यच्च अत्र ऐकारस्य उदाहरणमस्ति कृष्णधर ऐकत्वम् अकारात् एकारे परे वृद्धि ऐक् ऐ वृद्धि भवति तदा रूपं भविष्यति कृष्णैकत्वम् अत्र ओकारस्य अकार ओकारयोः वृद्धि भवति औकारः तदा रूपं भविष्यति गङ्गाधरोगाः गङ्गोगाः इति रूपं भविष्यति तद्वदेव अत्र सूत्रमस्ति वृद्धिरादेच इति सूत्रं वृद्धिसंज्ञाविधायकमस्ति वृद्धिरेचि वृद्धि विधायकं सूत्रमस्ति वृद्धिरादेयति तदनु अस्ति यणसन्धि यणसन्धेः अत्र उदाहरणचतुष्टयं बाहुल्येन भवति ईकारस्य ईकारस्य च स्थाने एकारः भवति उकारस्य उकारस्य स्थाने उकारः भवति ऋकारस्य ऋकारस्य स्थाने रेफा भवति ऋकारस्य स्थाने लकारः भवति अत्र सूत्रमस्ति इको यणचि एतद् वदति अचि परे भवेत् तदा एतेषां चतुर्णां वर्णानाम् अथवा